मूकपञ्चशती कटाक्षशतकं 41-50। कामाक्षि सन्ततमसौ हरिनीलरत्न स्तम्भे कटाक्षरुचि पुञ्जमये भवत्याः बद्धोऽपि भक्तिनिगलैः मम चित्तहस्ती स्तभं च बन्धमपि मुञ्चति हन्तचित्रम् कामाक्षि काष्यन्यपि सन्ततम् अञ्जनं च बिभ्रन्निसर्गतरलोऽपि भवत्कटाक्षः वैमल्यमन्वहम् अनञ्जनतां च भूयः स्थैर्यं च भक्तहृदयाय कथं ददाति मन्दस्मितस्तबकितं मणिकुण्डलांशुं स्तोमप्रवालरुचिरं शिशिरीकृताशं कामाक्षि राजति कटाक्षरुचेः कदम्बम् उद्यानमम्ब करुणाहरिणेक्षणायाः कामाक्षि तावक कटाक्ष महेन्द्रनील सिंहासनं श्रितवतो मकरध्वजस्य साम्राज्यमङ्गलविधौ मणिकुण्डलश्रीः नीराजनोत्सव तरङ्गितदीपमाला मातः क्षणं स्नपय मां तव वीक्षितेन मन्दाक्षितेन सुजनीरपरोक्षितेन कामाक्षि कर्मतिमिरोत्कर भास्करेण श्रेयस्करेण मधुपद्युति तस्करेण प्रेमापगापयसि मञ्जनमारचय्य युक्तस्मितांशुकृत भस्मविलेपनेन कामाक्षि कुण्डलमणि द्युतिभिर्जटालः श्रीकण्ठमेव भजति तव दृष्टिपातः कैवल्यदाय करुणारस किङ्कराय कामाक्षि कन्दलित विभ्रमशङ्कराय आलोकनाय तव भक्तशिवङ्कराय मातर्नमोऽस्तु परतन्त्रित शङ्कराय साम्राज्यमङ्गलविधौ मकरध्वजस्य लोलालकालीकृत तोरणमाल्यशोभे कामेश्वरी प्रचल दुत्पलवैजयन्ती चातुर्यमेति तव चञ्चलदृष्टिपातः मार्गेण मञ्जुकचकान्तितमोवृतेन मन्दायमानगमना मदनातुरासौ कामाक्षि दृष्टिरयते तव शङ्कराय सङ्केतभूमिम् अचिराद् अभिसारिकेव व्रीडानुवृत्तिरमणीकृतसागचर्या शैवालितां गलरुचा शशिशेखरस्य कामाक्षि कान्तिसरसिं त्वत्पाङ्गलक्ष्मीः मन्दं समाश्रयति मज्जन खेलनाय।